अतः द्वितीय अध्यायः सांख्ययोगः। सञ्जय उवाच तान् तथा कृपयाविष्टो अश्रुपूर्णकुलेक्षणं विषीदन्ते विदं वाक्यम् उवाच मधुसूदन। श्रीभगवानुवाच कृतस्त्वा कशलमिदं विषमे समुपस्थितम् अनार्यमजुष्टमस्वर्ग्यम् आकीर्तिकर्म अर्जुन। क्लैब्यं मास्माङ्गमा पार्थ नाएतत्त्वयुपद्यते शूद्रां हृदय दौर्बल्यं त्यक्त्वा उत्तिष्ठ परं तप। अर्जुनुवाच कथं भीष्ममहः सांख्ये द्रोण च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हर्वरिसूदन।